ஸ்ரீ மகாகணபதி பூஜை பண்ணோம் மஞ்சள் பிள்ளையார் பிடிச்சி வச்சுங்கோ மஞ்சள் கலந்த அக்ஷத உதிரி புஷ்பங்கள் எடுத்து வச்சுங்கோ தூப தீபம் ரெடி பண்ணி வச்சுங்கோ ஓம் தீபோ தீபோ

AHHHHH வக்கிய சூரியகோட்டி சமீனம் குருமே மகாகணே நமபதிபூஜை முடிஞ்சது அதுக்கு அதுக்கடுத்தது ஆதிசங்கரர் பூஜை ஆரம்பம் மஞ்சள் கலந்த அட்சதை எடுத்து வச்சுங்கோ உதிரி புஷ்பங்கள் எடுத்து வச்சுங்கோ சங்கல்ப மந்திரங்கள் வரும்போது பிரார்த்தனை பண்ணிங்கோ அடுத்தது அஷ்டோத்திரம் வரும்போது உதிரி புஷ்பத்தை வச்சு அஷ்டோத்திரம் பண்ணுங்கோ அதுக்கப்புறம் தூபம் தீபம் நைவேத்தியம் வரும்போது அதுக்கு உண்டான தூபம் தீபம் நைவேத்திய ஐட்டங்கள் எல்லாத்தையும் பக்கத்தில் எடுத்து வச்சுண்டு मन्द्र वंद स्लोवा पू जय जयशङ्करशङ्कर स्वस्ति श्रीमदखिलभूमण्डलङ्कार त्रयस्त्रिंशत्कोटिदेवता सेवित श्रीकामाक्षीदेवि सनाथ श्रीमदेकाम्रनाथ श्रीमहावि सनाद श्री, श्री, श्री हस्तिगिरिनाथ साक्षात्कारपरमाधिष्ठान सत्यव्रतनामाङ्गित दिव्यक्षेत्रे शारदामठसिताना अतुलितसुधारसमाधुर्यकमलासनकामिनि धम्मिल्लसंफुल्ल मल्लिका मालिका निश्यन्तमगरं सौवस्तिकवाङ्निकुम्भ विजृम्भणानन्ददुन्तिलितमनीषिमण्डलानाम् अनवरदाद्वैतविद्याविनोदरसिकाना निरन्तरालङ्कृतीकृतशान्तिदान्तिभूम्ना सकलभुवनचक्रप्रतिष्ठापकश्रीचक्रप्रतिष्ठाविख्यादयशोलङ्कृतानाम् निखिलपाषण्डशण्डकण्टकोत्पाटनेन विशदीकृतवेदवेदान्तमार्ग षण्मदप्रतिष्ठापकाचार्याणाम् श्रीमत्परमहंसपरिव्राजकाचार्यवर्य श्रीजगद्गुरु श्रीमच्छङ्करभगवत्पादाचार्याणाम् अधिष्ठाने सिंहासनाभिषिक्त श्रीमच्छन्द्रशेखरेन्द्रसरस्वतीसंयमीन्द्राणाम् अन्ते वासिवर्य श्रीमच्चयेन्द्रसरस्वतीश्रीपादानाम् तदन्ते वासिवर्य श्रीमच्छङ्करविजयेन्द्रसरस्वती श्रीपादानाञ्च च चरणनलिनयोः सप्रश्रयम् साञ्जलिबन्धं च नमस्कुर्मः श्रीशङ्कराचार्यलघुनामावलिः ॐ अष्टवर्षचतुर्वेदिने नमो नमः ॐ द्वादशाखिलशास्त्रविदे नमो नमः ॐ सर्वलोकख्यातशीलाय नमो नमः ॐ प्रस्थानत्रयभाष्यकृते नमो नमः ॐ पद्मपादादिसच्छिष्याय नमो नमः ॐ पाषण्ड्वान्तभास्कराय नमो नमः ॐ अद्वैतस्थापनाचार्याय नमो नमः ॐ द्वैतादिद्विपकेसरिणे नमो नमः ॐ व्यासनन्दितसिद्धान्ताय नमो नमः ॐ वादनिर्जितमण्डनाय नमो नमः षण्मदस्थापनाचार्याय नमो नमः ॐ षड्गुणैश्वर्यमण्डिताय नमो नमः ॐ सर्वलोकानुग्रहकृते नमो नमः ॐ सर्वज्ञत्वादिभूषणाय नमो नमः ॐ श्रुतिस्मृतिपुराणार्थाय नमो नमः ॐ श्रुत्येकशरणप्रियाय नमो नमः ॐ सकृत्स्मरणसन्तुष्टाय नमो नमः ॐ शरणागतवत्सलाय नमो नमः ॐ निर्व्याजकरुणामूर्तये नमो नमः ॐ निरहंभावगोचराय नमो नमः ॐ संशान्तभक्तहृत्तापाय नमो नमः ॐ सर्वज्ञानफलप्रदाय नमो नमः ॐ विमुखाय नमो नमः ॐ सत्तासामान्यविग्रहाय नमो नमः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीशङ्कराचार्यवर्याय नमो नमः ॐ ब्रह्मज्ञानप्रदायकाय नमो नमः ॐ अज्ञानतिमिरादित्याय नमो नमः ॐ सुज्ञानाम्बुदिचन्द्रमसे नमो नमः ॐ वर्णाश्रमप्रतिष्ठात्रे नमो नमः ॐ श्रीमते नमो नमः ॐ मुक्तिप्रदायकाय नमो नमः ॐ शिष्योपदेशनिरताय नमो नमः ॐ भक्ताभीष्टप्रदायकाय नमो नमः ओं सूक्ष्मतत्वस्यज्ञा नमो नम ओं कार्याकार्य प्रबोधकाय नमो नम ओम ज्ञान मुद्रांचितक नमो नम ओं शिष्यहृत्तापहारकाय नमो नम ओं पारिव्रज्याश्रमोर् नमो नम स्वतंत्र सर्वतंत्रवतंत्र नमो नम ॐ अद्वैतस्थापनाचार्याय नमो नमः ॐ साक्षात् शङ्कररूपभृते नमो नमः ॐ षण्मदस्थापनाचार्याय नमो नमः ॐ त्रयीमार्गप्रकाशकाय नमो नमः ॐ वेदवेदान्ततत्त्वज्ञाय नमो नमः ॐ दुर्वादिमदखण्डनाय नमो नमः ॐ वैराग्यनिरताय नमो नमः ॐ शान्ताय नमो नमः ॐ संसारार्णवतारकाय नमो नमः ॐ प्रसन्नवदनां भोजाय नमो नमः ॐ परमार्थप्रकाशकाय नमो नमः ॐ पुराणस्मृतिसारज्ञाय नमो नमः ॐ नित्यतृप्ताय नमो नमः ॐ महते नमो नमः ॐ शुचये नमो नमः ॐ नित्यानन्दाय नमो नमः ॐ निरातङ्काय नमो नमः ॐ निस्सङ्गाय नमो नमः ॐ निर्मलात्मकाय नमो नमः ॐ निर्ममाय नमो नमः ॐ निरहङ्काराय नमो नमः ॐ विश्ववन्द्यपदाम्बुजाय नमो नमः ॐ सत्त्वप्रधानाय नमो नमः ॐ सद्भावाय नमो नमः ॐ सङ्ख्यातीतगुणोज्वलाय नमो नमः ॐ अनघाय नमो नमः ॐ सारहृदयाय नमो नमः ॐ सुधिये नमो नमः ॐ सारस्वतप्रदाय नमो नमः ॐ सत्यात्मने नमो नमः ॐ पुण्यशीलाय नमो नमः ॐ सांख्ययोगविचक्षणाय नमो नमः ओम तपोराशये नमो नमः ओम महातेजसे नमो नमः ओम गुणत्रय विभाग विदे नमो नमः ओम कलिघ्नाय नमो नमः ओम कालधर्मज्ञाय नमो नमः ओम तमोगुण निवारकाय नमो नमः ओम भगवते नमो ओम भारती भारतीजेत्रे नमो शारदा आह्वान पंडिताय नमो नमः ॐ धर्माधर्मविभागज्ञाय नमो नमः ॐ लक्ष्यभेदप्रदर्शकाय नमो नमः ॐ नादबिन्दुकलाभिज्ञाय नमो नमः ॐ योगिहृत्पद्मभास्कराय नमो नमः ॐ अतीन्द्रियज्ञाननिधये नमो नमः ॐ नित्यानित्यविवेकवते नमो नमः ॐ चिदानन्दाय नमो नमः ॐ चिन्मयात्मने नमो नमः ॐ परकाय प्रवेशकृते नमो नमः ॐ अमानुषचारित्राढ्याय नमो नमः ॐ क्षेमदायिने नमो नमः ॐ क्षमाकराय नमो नमः ॐ भवाय नमो नमः ॐ भद्रप्रदाय नमो नमः ॐ भूरिमहिम्ने नमो नमः ॐ विश्वरञ्जकाय नमो नमः ॐ स्वप्रकाशाय नमो नमः ओम सदाधारा नमो नमः ओम विश्वबंधवे नमो नमः ओम शुभोदयाय नमो नमः ओम विशालकीर्तये नमो नमः ओम वागीशाय नमो नमः ओम सर्वलोकहितोत्सुकाय नमो नमः ओं कैलासयात्रा संाप्तचंद्रमौली प्रपूजकाय नमो नमः श्रीचक्रराजाख्ययंत्रस्थापन दीक्षिताय नमो नम ओं मनोरथाय नमो नम ओं ब्रह्मसूत्रोपनिषदभाष्यादिग्रंथकय नमो नमः ओम महामतये नमो द्विसप्तति मदो क्षेत्रे नमो नमः ఓం సర్వీవిజయప్రభవే నమో నమ కాషాయ వసనోపేత నమో నమ ఓం భస్మోద్ధూలి విగ్రహాయ నమో నమ జ్ఞానాత్మైదండాయ నమో నమ ఓం కమండలులసత్కరాయ నమో నమ ఓం వ్యాస సందర్శన సందర్శనప్రీతయ నమో నమ భగవత్పాదసాయ నమో నమ ॐ सौन्दर्यलहरे मुख्य बहुस्तोत्र बहुस्तोत्रविधायकाय नमो नमः ॐ चतुष्षष्टिकलाभिज्ञाय नमो नमः ॐ ब्रह्मराक्षसतोषकाय नमो नमः ॐ श्रीमन्मण्डनमिश्राख्य स्वयं पूज्य सन्नुताय नमो नमः ॐ तोटकाचार्य तोटकाचार्यसम्पूज्याय नमो नमः ॐ पद्मपादार्चिताङ्घ्रिकाय नमो नमः ॐ हस्तामलकयोगीन्द्र ब्रह्मज्ञानप्रदायकाय नमो नमः ॐ सुरेश्वराख्यसच्छिष्यसन्न्यासाश्रमदायकाय नमो नमः ॐ निर्व्याजकरुणामूर्तये नमो नमः ॐ जगत्पूज्याय नमो नमः ॐ जगद्गुरवे नमो नमः ॐ भेरीपटकवाद्याति राजलक्षणलक्षिताय नमो नमः ॐ सकृत्स्मरणसन्तुष्टाय नमो नमः ॐ सर्वज्ञाय नमो नमः ॐ ज्ञानदायकाय नमो नमः ॐ श्रीमच्छङ्करभगवत्पादेभ्यो ॐ श्रीर्भ्यो नमः हरिः ओम् श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरतमोदकम् सदा विमुक्तिसाधकं कलाधरावतं सकं विलासि अनायकैकनायकं विनाशिदेभदैत्यकं नताशुभाशुनाशकं नमामितं न विनायकं न नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेधरोधरं वरम् वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृता नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं कृदन्तरे निरन्तरं वसन्तमेव योगिनाम् चिन्तयामि सन्ततं महागणेश पञ्चरत्कलियोऽन्वहं प्रजल्पति प्रभात के हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुसाहिदीं सुपुत्रताम् युरष्टभूतिमभ्युपैति शोचिरा श्री दीपत् धूपं विशुद्धविज्ञानघनं शुचिहार्दं तपोनुदं दयासिन्धुं लोकबन्धुं शङ्करं नौमि सद्गुरुम् श्रीशङ्करभगवत्पादेभ्यो नमः प्रापयामि दीपं शङ्करं भगवत्पादं परहं सन् जगद्गुरुं षण्मतस्थापकं स्तौमि शान्तम् अद्वैतबोधकं श्रीशङ्करभगवत्पादेभ्यो नमः दीपं दर्शयामि नैवेद्यम् अन्नम् चतुर्विधं स्वादु पति नानाव्यञ्जनशोबाढ्यम् नैवेद्यम् प्रतिगृह्यताम् श्रीशङ्करभगवत्पादेभ्यो नमो नमः महा, महानैवेद्यम् निवेदयामि नैवेद्यानन्तरम् आचमनीयम् समर्पयामि अमृतपानीयम् समर्पयामि कर्पूरहारति चन्द्रादित्यौ च धरणिः विद्युत् अग्निस्त्वमेव च त्वमेव सर्वज्योतींषि भजनीराजनं प्रभो श्रीशङ्करभगवत्पादेभ्यो नमो नमः कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि हरिः ओम् विधिताखखिलशास्त्रसुधा जलधे महितोपनिषत्कथितार्थनिधे हृदये कलये विमलं चरणं भव शङ्कर शरणम् करुणावरुणालय पालय मां रचयाखिलदर्शनतत्त्वविदं भवशङ्करदेशि कमे शरणम् भवता जनता सुहिता भविता निजबोधविचारणचारुमते कलयेश्वर जीवविवेकविदं भवशङ्करदेशि कमे शरणम् भव एव भवानिति मे नितरां समजायत चेतसि कौतुकिता मम वारयमोहमहाजलधिं भवशङ्करदेशिकमे शरणं सुकृतेऽधिकृते बहुधा भवतो भविता समदर्शनलालसता अतिदीनमिमम् परिपालय माम् भवशङ्करदेशि कमे शरणम् जगदीमवितुम् कलिता कृतयो विचरन्ति महामहसच्छलतः अहि मां सुरिवात्र विभासि गुरो भवशङ्करदेशि शरणम् गुरुपुङ्गवपुङ्गवकेतन समतामयतां न हि कोऽपि सुधीः शरणागतवत्सलतत्वनिधे भवशङ्करदेशिकमे शरणम् विदितानमया विशदैककला न च किञ्चन काञ्चनमस्ति गुरो धृतमेव विदेहि कृपां सहजां भवशि कमेशरणं भवशङ्करदेशि कमे शरणं भवशङ्करदेशि कमेशरणं इ श्री आदिशङ्कर जयन्ती पूज पु अदकपा मङ्गलहारति एकलम्